ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರಗಳು ನಮಃ ಇದೂತಂ ರಾಮಸ್ಯ ಸುಖದಂ ಚ ಸುರದ್ರುಮಂ ಶ್ರೀ ಮಾರುತಾಸ್ಮ ಸಂಭೂತಂ ವಿದ್ಯುತ್ಕಾಂಚನಸನ್ನibhಂ ಪೀನವೃತ್ತ ಮಹಾಬಾಹುಂ ಸರ್ವಶತ್ರುನಿವಾರಣಂ ರಾಮ ಪ್ರಿಯತಮಂ ದೇವಂ ಭಕ್ತಾ ಭೀಷ್ಟಪ್ರದಾಯಕಂ नानारत्नसमायुक्तम् कुण्डलादिविराजितम् द्वात्रिशल्लक्षणोपेतम् स्वर्णपीठविराजितम् त्रिशत्कोटिबीजसंयुक्तम् द्वादशावर्तिप्रतिष्ठितम् पद्मासनस्थितम् देवम् षट्कोणमण्डलमद्यगम् चतुर्भुजम् महाकायम् सर्ववैष्णवशेखरम् गदाभयङ्करम् हस्तौ हृदि स्तु सुकृताञ्जलिम् हंसमन्त्रप्रवक्तारम् सर्वजीवनियामकम् प्रभञ्जनशब्दवाच्येन सर्वदुर्मतभञ्जकम् सर्वदाभीष्टदातारम् सताम् वैदृढमाहवेत् अञ्जनागर्भसम्भूतम् सर्वशास्त्रविशारदम् कपीनाम् प्राणदातारम् सीतान्वेषणतत्परम् हनतत्परम् लक्ष्मणप्राणदातारयूतपम् जानकीनाथश्च किङ्करम् वासिनम् चक्रतीर्थस्य दक्षिणस्तगिरौ सदा तुङ्गाम्बोधितरङ्गस्य वातेन परिशोभिते नानादेशगते सद्भिः सेव्यमानम् नृपोत्तमैः धूपदीपादि दी नैवेद्यः शक्तितः भजामि श्रीहनुमन्तम् हेमकान्ति समप्रभम् व्यासतीर्थयतीन्द्रेण पूजितम् च विधानतः त्रिवारम् यः पठे नित्यम् स्तोत्रम् भक्त्या द्विजोत्तमः वाञ्छितम् लभते भीष्टम् षण्मासाभ्यन्तरे पुत्रार्थी पुत्रार्तिलभते पुत्राम् यशोर्तिलभते यशः विद्यार्थी धनार्थी वि सर्वतामास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहो सयाति नरकम् ध्रुवम् यन्त्रोद्धारकस्तोत्रम् षोडशश्लोकसंयुतम् श्रवणम् कीर्तनम् वा सर्वपापैः प्रमुच्यते इति श्रीव्यासराजकृत यन्त्रोद्धारक हनुमत्स्तोत्रम् सम्पूर्णम् भारतीरमणमुख्यप्राणान्तर्गत श्रीकृष्णार्पणमस्तु धन्यवादः